व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य विषये विचारः प्रचलति। साम्प्रतं यस्मिन् सूत्रे विचारः जायमानो वर्तते तत्सूत्रमस्ति स्यासिट् सीयुड्ताशिषु भावकर्मणोरुपदेशे जनग्रहदृशां वाचिण्वदिश्च। पूर्वदिने यः विचारः सञ्जातः तत्र कीदृशम् एतस्य अन्यस्वरूपं स्यात् इति विषये तत्र चर्चा आसीत्। अनन्तरं तत्र तस्मिन् विषये एव पुनः अपि चिन्तनं जातं यत् इट् च इत्युच्यते तत् कस्य अयम् इट् भवति इति तस्य विषयेपि विचारः सञ्जातः। अग्रे तावत् विचारपरम्परायामेव इट् प्रसङ्गे एव अत्र पुनः विचारः प्रवर्तते भगवतः भाष्यकारस्य के पुनः इमम् इटं प्रयोजयन्ति इति प्रश्नः। अर्थात् इडुद्देशतावच्छेदकं किम् इति एतस्य विषये तच्चिन्तनं वर्तते। तत्र उच्यते ये अनुदात्ताः ते इटं प्रयोजयन्ति इति पूर्वं विचारः प्रवर्तते। अनन्तरम् अथ ये उदात्तास्तेषां कथम् इति प्रश्नः भवति। अत्र अर्थात् ये उदात्ताः भवन्ति तत्र तेषां कथम् इडागमस्य प्रयोजनं भवति इति उच्यते। तदा कथयति भाष्यकारः सिद्धं तेनैव परत्वात्, अर्थात् तेनैव परत्वात् सिद्धं भवति। अत्र के पुनः इमम् इटं प्रयोजयन्ति इत्यस्य तात्पर्यं किमस्ति। अर्थात् सर्वेभ्यः इष्यते न च प्राप्नोति इति मत्वा एवं प्रश्नः जातः के पुनः इटं प्रयोजयति, अर्थात् इट् उद्देश्यतावच्छेदकाः के भवन्ति इत्यर्थः। अत्र उत्तरं भवति ये अनुदात्तः। अत्र ये अनुदात्तः भवन्ति तत्र भवति, ये उदात्तः भवन्ति तत्रापि परत्वात् सिद्धं भवति इत्येव रूपेण तस्य तात्पर्यम् आयाति। किन्तु अयं विषयः अनुत्तरितः भवति इति कृत्वा भाष्यकारः पुनः एतस्मिन् विषये स्वीयं समाधानं प्रस्तौति। स कथयति उदात्तेभ्योऽपि अनेनैव इड् एषितव्यः, अर्थात् अनेनैव सूत्रेण उदात्तेभ्यः अपि इडागमः भवति। तत्र इडागमः एषितव्यः। प्रश्नः भवति किं प्रयोजनं भवति तस्य। उच्यते यदा क्री धातुः तस्मात् ऋणिच् प्रत्ययः अत्र भवति हेतुमत् ऋणिच् तेन कारयति कारयतः कारयन्ति इति भवति। एवं आत्मनेपदे हेतुः णिचश्च इति सूत्रेण आत्मनेपदम् अपि भवति। यदा कर्तृगामी क्रियाफलभं भवति तदा कारिष्यते इति लृट् लकारे रूपं भवति, तत्र इडागमः भवति स्य अपरे। एवं हारिष्यते अत्र किं स्यात्। उच्यते अत्र इटः असिद्धत्वाडेरण्डिटि इति णिलोपः यथा स्यात् एतदर्थं तदुच्यते। इटः असिद्धत्वात् अडेरनिटि इति सूत्रेण पूर्वं णिलोपः, अनन्तरं तत्र
इडागमो भवति एवं रूपेण तत्र साधितम्। एतद् विषये अत्र कैयटः व्याख्यानं विदधाति। अत्र उदात्तेभ्योऽपीति प्रतीकमादाय तत्र कथयति कैयटः, अथवा शिष्याचार्यदेशीययोः के पुनः इत्यादिके प्रश्नप्रतिवचने परत्वात् इत्यन्ते। शिष्य आचार्य देशीययोः अत्र तत्र के पुनः इत्यादि प्रश्ने इत्यादिके प्रश्नप्रतिवचने परत्वात् इत्यन्ते। परत्वात् तेनैव सिद्धम् इत्युक्तं वर्तते। तत्र आचार्यः कथयति अग्रेपि उदात्तेभ्योऽपीति, अर्थात् उदात्त ग्रहणं च उपलक्षणम्। कस्य उपलक्षणं भवति उदात्त ग्रहणं? ऋद्धनोः स्येः इत्यनुदात्तेभ्योऽपि इड् विधानात्। यतो हि ऋद्धनोः स्येः इति यत् सूत्रं वर्तते तत्सूत्रं ऋदन्तस्य अथ च हन धातोः अत्र स्य परे इडागमस्य विधानं करोति इति एतत् सूत्रं कथयति तावत्। ऋद्धनोः स्येः इति उच्यते तावत्। जय श्री राम। तत्रोच्यते तत्र स्यस्य इट् भवति। ऋदन्तस्य हन् धातोश्च परस्य स्यस्य इडागमः भवति ऋद्धनोसि इति सूत्रेण। तत्र हारिष्यते इत्यत्र कारिष्यते इत्यत्र हानिष्यते इत्यत्र अनेन इडागमः स्यात्। तुल्यत्वात् न्यायस्तेभ्योऽपि अनेनैव इड् विधि। यदा सर्वत्र भवति अनेनैव अर्थात् स्यसिच् इत्यादि सूत्रेण इड् विधि स्यात्। तत्रोच्यते इटः असिद्धत्वादिति। एतस्य किं तात्पर्यं वर्तते? तद्विषये अत्र कैयटः कथयति, ततश्च अनिटि इति प्रतिषेधाभावात् सिद्ध्यति णिलोपः। अर्थात् तस्य इटः असिद्धत्वात् इड् परत्वाभावात् अत्र णिलोपः भवति इत्यर्थः। अपि च इट् संनियोगेन विधीयमानः चिण्वद्भावोऽपि तत्र तथैव अत्र सिद्धं भवति। अन्यथा एतदभावे चिण्वद्भावो न स्यात्। संयोगशिष्टानाम् अन्यतरापाये द्वितीयस्यापि अभावः भवति। अतएव उक्तम् अपि वर्तते, एका परिभाषा वर्तते तत्र संयोगशिष्टानाम् एकस्यापाय अपरस्यापायो भवति इति रूपेण। अन्वाचये तु विज्ञायमाने स्यात् चिण्वद्भावः। अन्वाचये तु विज्ञायमाने अर्थात् तत्र चकारः अन्वाच्यार्थे वर्तते चेत् तर्हि तत्र चिण्वद्भावः अत्र स्यात्। यथा कर्तुं क्यं सलोपश्च इति सूत्रेण सलोपाभावेऽपि भवति अत्र कैयटः प्रतिपादितवान्। अत्र अन्वाचे इत्यस्य किं तात्पर्यम्? अत्र यः कैयटः कथितवान् अन्वाचये तु विज्ञायमाने स्यात् चिण्वद्भावः इत्युक्तवान्। यतो हि यः चकारः भवति, चकारस्य तावत् चत्वारः अर्थाः वर्तन्ते। येषां विवेचनं
द्वंद्व समास प्रकरणे जातम समुच्चय अन्वाच्य इतरेतर योग समाहार इति चार्थाः चतुर्धाः वर्तन्ते। तत्र अन्वाच्य इत्युक्ते तत्र यथा अत्र उक्तं वर्तते अन्वाच्य विषये तत्र एकस्य कार्यस्य अनन्तरम् अपरस्य कार्यस्य विधानाय कथनमेव अन्वाच्यः भवति। यथा भिक्षाम् अट् गां चानय, अत्र भिक्षामट् इति एकं कार्यम् अनन्तरं तत्र तेनैव सह गां चानय इति एवं भवति। अर्थात् भिक्षायाः अटनानन्तरं तत्र गवां चानयनं भवतु भवता इति एवं रूपेण उक्तं वर्तते। अतः अत्र अन्वाच्य इति वर्तते। अर्थात् एकस्य कार्यस्यानन्तरम् अप्रकार्यस्य साधनम् इति एवं रूपेण अन्वाच्य इति चकारः चिण्वोदिष्टो इति चकारस्य कथनं वर्तते। किन्तु अत्र नागेशाय तस्मिन् विषये कथयति असति तात्पर्यग्राहके चकार प्रयोगे समुच्चयस्यैव प्रतीतेः सयुक्त इति भावः। अर्थात् कश्चन तात्पर्यग्राहकत्वेन वर्तते चेत् चकार प्रयोग एक चकार प्रयोगे तर्हि तत्र अन्वाच्यः भवितुम् अर्हति। किन्तु यत्र तात्पर्यग्राहकः कश्चन नास्ति अस्यावस्थायां यः चकारः प्रयुज्यते तस्य समुच्चयः एव अर्थः भवति, अन्वाच्यः न भवति इत्येव रूपेण स प्रतिपादितवान्। अस्तु तावत् वयम् अग्रे पश्यामः। अग्रे भाष्यकारः किम् एतस्मिन् विषये विचारयति। सः कथयति कथं पुनः इच्छता भवता उदात्तेभ्यः अनेन इट् लभ्यः न पुनः अनेन अस्तु तेनैव तेनेति तेनैव स्याद् विप्रतिषेधेन। किं तात्पर्यं वर्तते? कथं पुनः इच्छता भवतः उदात्तेभ्यः अनेनैव इट् लभ्यः। अनेनैव इत्यर्थः अर्थात् अत्र ऋद्धनोः सेः इत्यनेन इट् लभ्यः इति भवान् वदति। न पुनः अनेन अस्तु तेनेति, पुनः अस्तु अर्थात् चिण्वदिट् इत्यनेन भवतु, तेन इति तेनैव स्यात् इति विप्रतिषेधेन, प्रतिषेधेन तेनैव स्यात्। अर्थात् परत्वात् अनेनैव इत्यस्य आगमस्य कृते विहितं वर्तते। अर्थात् परत्वात् उदात्तेभ्यः इट् भवति तद् ऋद्धनोस्य इत्यनेनैव भवितुम् अर्हति। ऋद्धनोस्य इति अनुदात्तेभ्योऽपि इट् विधानात् अत्र चिण्वदिषि उदात्तेभ्यः भवति इति तात्पर्यं वर्तते। अतएव अत्र प्रश्नः भवति अत्र उदात्तेभ्यः अनेनैव इट् लभ्यः। अनेनैव अर्थात् अत्र स्यासिच् इट् इत्यनेन इट् लभ्यः, न पुनः अनेन अस्तु तेनैव। अनेन अर्थात् ऋद्धनोस्य इत्यनेन तेनैव स्यात् इति विप्रतिषेधेन। एतद्विषये अत्र महच्चिन्तनं वर्तते भाष्यकारस्य। भाष्यकारः कथयति नित्योऽयम्, अर्थात् अयं विधिः नित्यः। चिण्वदिट् इत्यनेन इडागमः यः भवति स्यस् इत्यनेन कृतेपि तस्मिन् प्राप्नोति अकृतेपि प्राप्नोति। तदा उच्यते न तु अस्मिन् कृते स प्राप्नोति, अस्मिन् कृते तु न भवितुम् अर्हेत। तदा उच्यते कथं न भवितुम् अर्हेत? उच्यते अबलादित्वात्, यतो हि बलादिलक्षणः इडागमः। अर्धात्कस्य बलादेः इति सूत्रेण तत्र अर्धात्कस्य बलादेः इडागमस्य स अनुवृत्तिर्भवति। अतः अत्र अबलादित्वात् कथम् अत्र इडागमः स्यात् इति प्रश्नः भवति। तस्मात् अनेनैव इट् एषितव्यः, यतो हि अयम् इट् आगमः शशिष्टि युक्ताशिषि इति सूत्रेण यः विधीयते सः बलादेः न भवति, अबलादेरपि भवति इति कृत्वा अनेनैव इट् एषितव्यः इति कथनस्य तात्पर्यम्। तथैव अत्र कैयटोऽपि चिन्तयति, यतो हि अयं शशिच् इत्यादि सूत्रेण विहितः यः इडागमः सः बलादेः अपेक्षणं न विदधाति।
अतएव कथयति बलादित्वापेक्षणात् आकृति पक्षे च शब्दांतरत्वाभावा शब्दांतर प्राप्त्यापि नास्ति अनित्यत्व। आकृति पक्ष नाम जाति पक्ष शब्दांतरत्वाभावात् तते इट्त्वं नाम तदानुपूर्वी मत्ता इकारोत्तर टकारत्वम् तत्र इट्त्व धर्मः यादृशः चिण्वदिति वर्तते तथैव बलादिति अपि वर्तते। तेन शब्दान्तरत्वात् प्राप्नुवन् रिधिरनित्यः इति एतस्य तात्पर्यं न आयाति। कथमिति शब्दान्तरत्वाभावात् शब्दान्तर प्राप्त्यापि नास्ति अनित्यत्वम् अतएव तस्य अनित्यत्वं भवति अतः नित्यत्वं भवत्येव। भावकर्मार्थापेक्षणात् अस्य बहिरंगत्वम् इति चेत् कश्चन कथयति यत्र भावकर्मार्थापेक्षण अपेक्षयति अयमिडागमः चिण्वदि अस्यसि इति सूत्रेण विहितः तर्हि तस्य बहिरंगत्वं स्यात् तदा उच्यते तस्यापि बलादित्वापेक्षात् बहिरंगत्वमेव। अतः न एतस्य अंतरंगत्वं न च तस्य अंतरंगत्वम्। अतः अंतरंग बहिरंग भावमादाय अत्र असिद्धत्वादि कथनम् उचितं न भवेत् इति कृत्वा नित्योऽयं विधि इति कथनस्य आशयः अयं सिद्ध्यते। तत्र प्रश्नः भवति तर्हि व्यक्तिपक्षे दोषः स्यात्। अत्र तु भवतः कथनं वर्तते जातिपक्षे ततः शब्दान्तरस्य प्राप्तुं नित्यः इति नियमस्य अत्र प्रसक्तिरेव न स्यात्। तर्हि व्यक्तिपक्षे तु भवितुमर्हति। तर्हि कथम् अत्र विचारः भवितुमर्हेत् एतस्य विषये नागेशः कथयति अत्र वस्तुतः अत्र लक्ष्यानुसारात् कृताकृतप्रसंगित्वमात्रेण नित्यत्व अंगीकार इति वेद्यम्। अनेन तत्र लक्ष्यानुरोधात् कृताकृतप्रसंगित्वमात्रमेण नित्यत्वं स्वीक्रियते तथा भूतेन स्वीक्रियते। अपि च एकः अपरोपि अत्र नियमः भवति एकतरपक्षेण लक्ष्यसिद्धौ पक्षान्तरेण दोषदानम् अनुचितम् इति नियमः वर्तते। यदा जातिपक्षमादाय लक्ष्यसिद्धिर्भवति तर्हि व्यक्तिपक्षमादाय तत्र दोषं दातुं न शक्यते इति कृत्वा अत्र लक्ष्यसिद्धिः अनया रीत्या भवत्येव। अतः व्यक्तिपक्षमादाय तत्र दोषं दातुं नैव शक्यते। अपि च अत्र भावकर्मार्थपेक्षणात् अस्य बहिरंगत्वम् इत्युक्तं तद्विषये अतीव शोभनतया अत्र विचारयति नागेशः। यतोहि नागेशमते तावत् शब्दकृत एव अंतरंग बहिरंग भावः न तु कृतः अंतरंग बहिरंग भाव भवति इति कृत्वा अत्र यः अर्थकृत बहिरंगस्य प्रयोजनं तत्र दत्तं तन्न भवितुमर्हति इति कैयटमतस्य अत्र खण्डनं भवति। तात्पर्यं किं भवति अर्थकृत बहिरंगस्य स्वीकृतिः कथं न क्रियते इति तावत् प्रश्नः उदेति। तत्र उच्यते एतत् शब्दशास्त्रम् शब्देव सर्वं कार्यं प्रवर्तते इति कृत्वा शब्दकृतं यत्र कुत्रापि अंतरंग बहिरंग भावः प्रवर्तते तत्तु अंगीक्रियते। संज्ञास्वरूपमादाय अर्थविशेषमादाय वा यत्र अंतरंग बहिरंग भावः कश्चन तत्र प्रवर्तयति तन्न समीचीनम् अर्थकृत बहिरंगस्य अस्वीकरणात् इति सम्यक्तया विवेचितो वर्तते अयं विषयः परिभाषेन्दु शेखरे। अस्तु तावत् वयम् अत्र अग्रे सरामः। कानि पुनः अस्य योगस्य प्रयोजनानि एतत् सूत्रं यद् वर्तते एतस्य कानि प्रयोजनानि भवितुमर्हति किमर्थम् एतत् सूत्रं लिखितम् इत्यर्थः उपदिष्टं वा वर्तते। यतोहि सर्वेषाम् उपदेशः वर्तते लेखनं नास्ति लेखनं तु इति केवलम् अस्माकं व्यवहारे प्रवर्तते इति कृत्वा उपदेशः एव भवति। अतएव एते सर्वे
अपि ये विषयाः वर्तन्ते सूत्रप्रभृतयः ते सर्वे उपदेशपदेन गृह्यन्ते धातुसूत्रगुणोणादिवाक्यलिङ्गानुशासनम् इति वचनस्य सत्त्वात्। अतएव कानि पुनः अस्य योगस्य एतस्य सूत्रस्य प्रयोजनानि सन्ति। तदा अत्र श्लोकवार्तिकम् एकं प्रवर्तितं वर्तते। वृद्धिश्चिण्वद् युक् हन्तेश्च घत्वं दीर्घाश्चोक्तो यो मितां वा चिणीति। एतत् पूर्वार्धं पद्यं वार्तिकस्य। प्रथमं प्रयोजनं वर्तते वृद्धि। यदा चिण्वद् भावः भवति तर्हि अत्र वृद्धिः प्रयुज्यते। यथा हन धातोः अत्र तत्र कर्मणि लकारे तप्रत्यये लिट् लकारे क्षमतां तत्र लिट् लकारे तप्रत्यये तत्र लादेशे हन त इत्यत्र तस्य एत्वे हन ते इत्यवस्थायाम् अत्र यदा स्यतासि लृटो इति स्य इति प्रत्ययः भवति हन स्यात् ते इत्यवस्थायाम् अत्र अनेन सूत्रेण चिणिद्भावः इडागमश्च भवति। चिणिद्भावस्य अत्र सत्त्वात् अत्र हन घटकस्य यः हकार घटकः अकारः अतुब्धा इति सूत्रेण तत्र वृद्धिः भवति। हा न इ स्य ते इति जायते। तो एवं दीर्घस्य उदाहरणं वर्तते। तो वृद्धिः प्रयोजनं चेष्यते चायमिष्यते। अत्रापि ची चयने धातुः। तत्र यदा चिणोद्भावः न भवति तदा चेष्यते इति जय श्री राम। यदा चिणोद्भावः इडागमश्च भवति तदा चायिष्यते इति रूपं भवति। एवं युक् प्रयोजनं वर्तते। ग्लास्यते ग्लायिष्यते तत् ग्लैहर्षक्षय इति धातुः। अत्रापि यदा प्रत्ययः कर्मणि तदा लट् लकारे तत्र तादेशे स्य प्रत्यये ग्लै स्यात् ते इत्यवस्थायां तस्य आत्वे ग्लाय स्यात् ते इत्यत्र ग्लास्यते इति रूपं भवति। यदा चिणोद्भावः इडागमश्च तदा युगागमे सति ग्लायिष्यते इति रूपं जायते। अत्र युगागमस्य प्रयोजनं वर्तते। एवं हन धातुः वर्तते। तत्रापि हन्तेश्च घत्वं प्रयोजनं वर्तते। यदा हनिष्यते हानिष्यते घानिष्यते तो घानिष्यते इति भवति। चिणोद्भावात् अत्र हकारस्य अत्र घकारः भवति कुत्वं भवति। हनिष्यते हनिष्यते इत्यत्र तु तावत् रिद्धनोः से इत्यनेन इडागमः। घानिष्यते इत्यत्र सितासि इति सूत्रेण इडागमः चिणोद्भावः। अतएव घत्वं दीर्घत्वञ्च तेन घानिष्यते इति भवति। दीर्घश्च उक्तः यो मितां वा चिणीति स च प्रयोजनम्। दीर्घश्च उक्तः यत्र दीर्घः यः उक्तः वर्तते तत्र मितां ह्रस्वः भवति। तत्र चिणि परे विकल्पेन तत्र ह्रस्वः भवति। तेन यथा शम धातुः वर्तते। शमिष्यते शामिष्यते इति रूपद्वयं वर्तते। विकल्पेन अत्र वृद्धेर्विधानात् एवं तमिष्यते तामिष्यते इत्यत्र। तो इत्थं व्याख्यानम् अत्र पूर्वार्धस्य अत्र श्लोकवार्तिकस्य अत्र जातम्। उत्तरार्धस्य व्याख्यानम् अधुना क्रियते। इड्चा सिद्धस्तेन मे लुप्यते णिर्नित्यश्चायं बल निमित्तो विघाति। अत्र इटः असिद्धत्वात् णेरनिट् इति णिलोपः यथा स्यात्। अत्र यदा इटः असिद्धत्वं भवति चिणोदिट् इति सूत्रेण इटः यदा असिद्धत्वं जायते तदा णेर्निट् इति अत्र इट् परत्वाभावात् णेर्लोपो भवति इति एतस्य प्रयोजनं वर्तते। नित्यश्चायं बलनिमित्तः। बलनिमित्तः यः इडागमः सः नित्यः भवति। प्रश्नः भवति कथम् अयं नित्यः? तदा उच्यते कृताकृत प्रसंगित्वात्। कृताकृत प्रसंगी विधिर्नित्यः। कृताकृत प्रसंगी ही अयम्। कृतेपि तस्मिन् इति साप्तमिके आर्धात् कस्येड् बलादेः इति पुनः अनेन अयं भवति। अर्थात् आर्धात् कस्येड् बलादेः इति सूत्रेण
इडागमे सत्यपि अनेन इडागमः भवति इत्यर्थः। किन्तु अस्मिस्तु विहिते बलादित्वस्य निमित्तस्य विहतत्वात् साप्तमिको न भवति। तात्पर्यं किं? यदा अत्र चिण्वति इडागमः भवति तर्हि बलादि परत्वाभावात् आधात् कस्यचित् बलादिने इडागमः न भवितुमर्हति इति तात्पर्यं वर्तते। कथं न भवति? निमित्तस्य विहतत्वात्, निमित्तस्य बलादिरूपस्य विहितत्वात् इडागमसत्वात् बलादित्वं नश्यति। जय अतः श्री साप्तमिकः राम। अर्थात् आर्धात् कस्यचित् बलादेः इति सूत्रेण विहितः इडागमः स न भवति इत्यर्थः। अतएव सः अनित्यः। अयम् इडागमः ससिट् तासिस् इति सूत्रेण विहितः सः नित्यः भवति। बलादिलक्षणे इडागमे कृते प्राप्नोति अकृते प्राप्नोति। कथमिति? तत्र बलादिनिमित्तत्वं तस्य नास्ति इति कृत्वा सः नित्यः विधिः। अयं तस्य निमित्तं विहन्ति तस्मात् अयं नित्यः। स तु अस्य निमित्तं न विहन्ति। स तु अर्थात् यः साप्तमिकः इडागमः सः अस्य नाम ससिट् तायिस् इत्यस्य निमित्तं यद्वर्तते तं न विहन्ति। अतः अयं विधिः नित्यः अर्थात् ससिट् इति सूत्रेण विहितः इडागमः सः नित्यः। बलादिलक्षणार्थात् आर्धात् कस्यचित् बलादेः इति सूत्रेण विहितः इडागमः सः अनित्यः भवति इति एतस्य तात्पर्यम् एवं तत्र कथितवान् भाष्यकारः। तो एवं अत्र विचारः सञ्जातः यत् प्रयोजन विषय अर्थात एतस्य सूत्रस्य यानि प्रयोजनानि कथितानि तानि वृद्धिविधानम् एवं तत्र युगागम विधानम् एवं दीर्घविधानम् हन्तेः घत्वविधानम् एवं भूतानि प्रयोजनानि अत्र दर्शितानि। अधुना तावत् सूत्र विषये एव यतोहि अत्र पदकृत्यं विचार्यते भाष्यकारेण। तत्र स्यासित् शीयुक्ताशिषु भावकर्मणोः उपदेशे इति उपदेशे इति पदस्य ग्रहणं वर्तते। एतस्य किं तात्पर्यं वर्तते? कथम् उपदेशे इति पदम् अत्र दत्तं वर्तते? अथ उपदेशग्रहणं किमर्थम् इति प्रश्नः। तदा उच्यते चिणवद्भाव उपदेशवचनम् ऋकारगुणबलीयस्त्वात् इति वार्तिकं प्रस्तौति वार्तिककारः। किं तात्पर्यम् एतस्य वार्तिकस्य? पश्यामस्तावत्। चिणवद्भावे उपदेशवचनं क्रियते। सर्वत्र उपदेशवचनस्य सम्बन्धः नास्ति। कुत्र वर्तते? चिणवद्भावविषये उपदेशवचनं क्रियते। किमर्थं? ऋकारगुणस्य बलीयस्त्वात्। ऋकारगुणस्य अत्र ऋकारस्य गुणः स्यात्। ऋकारगुणस्य बलीयस्त्वात् अत्र उपदेशवचनं करिष्यते। कुत्र? कारिष्यते। कथं न स्यात्? परत्वाद् गुणे रपरत्वे च अनजन्तत्वात् चिणवद्भावः न प्राप्नोति। एवं तात्पर्यं वर्तते। यथा अत्र क्री धातुः अत्र कर्मणि लकारः भवति लृट् लकारः त प्रत्ययः क्री त अत्र टितात्मनं टेरे इति एत्वे सति क्रीते इति भवति। सितासि लिरुटोः तेन स्य इति प्रत्यये क्री स्य ते इति अत्र स्य इत्यस्य आर्धत्वात् तस्य गुणः भवति। तो गुणस्य सत्वात् अत्र किं भवति? अजन्तत्वं न भवति। अजन्तत्वाभावात् चिणवद्भावादिकं कार्यं न भवितुमर्हेत्। किन्तु उपदेशे तत्र अजन्तत्वं भवत्येव तस्य इति कृत्वा यस्मिन् काले चिणवद्भावस्य स्थितिः तस्मिन् काले गुणस्यत्वात् अनजन्तत्वं वर्तते। फलतः अत्र चिणवद् न स्यात्। तद्भवेन्नाम एतदर्थम् अत्र उपदेशे इति क्रियते। उपदेशे क्री धातोः अजन्तत्वात् तत्र चिणवद्भावः भवति इत्यस्य आशयः
एतदर्थम अत्र उपदेश ग्रहणं कृतं वर्तते इत्येवम् अत्र प्रतिपादितम्। अत्र विषये तावत् यद्यपि अत्र बहुअधिकं कैयटः न विचार्यते, केवलं एवमेव अत्र ऋकारगुणस्य इत्येतस्मिन् विषये कथितवान्। अन्येषां तु गुणः अजन्तत्वं न विहन्ति, नित्यत्वात् चिणद्भावः सिद्ध्यति। अन्येषाम् अर्थात् ऋकारभिन्नानाम् अजन्तत्वं न विहन्ति, नित्यत्वात् चिणद्भावः सिद्ध्यति। चायिष्यते लाविष्यते इति भावः इति एवं तात्पर्यमुच्यते। अत्र तु हन्यते इत्यर्थः। एतद्विषये अत्र नागेशः किञ्चित् भिन्नं प्रतिपादयति। पश्यामस्तावत् कः अभिप्रायः नागेशभट्टस्य। ऋकारान्त गुणस्तु प्रसंगावस्थायामेव रपरत्वात् अजन्तत्व विघातकः इति भावः, न च उपदेश ग्रहणे कृतेपि उपदेशे यः अच तदन्तस्य इत्यर्थे चाय विष्यते इत्यादौ अपि अनुपपत्तिः स्यात्। उपदेशे यः तदन्तत्वाभावात् एवं कारिष्यते इत्यादौ अपि दोषः। उपदेशे यद् अजन्तत्वम् इत्यर्थस्तु ण्यन्तेऽपि अनापत्यः कर्तुम् अशक्यः। न च ण्यन्ते लोपवृत्तौ अलविधौ स्थानिवत्वाभावात् उपदेशे यः अच तदन्तत्वम् अपि दुरुक्पादम् लोपात् परत्वेन आर्धातुकस्य इति इट् वा स्यात् तम् नित्यत्वेन बाधित्वा चिणोदिष्ट च प्रवृत्तेः अदोषात् विप्रतिषेधे आभिया सिद्धत्वाभावेन णिलोपात् परत्वात् अस्यै प्रवृत्तेश्चेति वाच्यम्। अतो लोपः इत्यनेन आर्धातुकोपदेशे यदन्तत्वम् इत्यर्थेन अदोषात् तत्रैव अत्राप्यावृत्त्या स्युडादि विशेषणत्वं च इत्यतो दोषात् एवं रूपेण प्रतिपादितं। तस्य आशयः अयमेव वर्तते यत् यद्यपि तत्र चेत् एवं अर्थात् उपदेशः यः तदन्तत्वं न भवति, अर्थात् उपदेशे यः अच सः सर्वत्र न तिष्ठति। अन्यत्रापि गुणे कृते भिन्नः अच भवति इति कृत्वा तादृशस्य अचः असम्भवात् तत्र कथं प्रवृत्तिः स्यात् इति कथनस्य आशयः। तद्विषये एव अत्र भाष्य कथयति यत् अत्र यतोहि अत्र सिद्धत्वं यत् कथितम्, असिद्धत्वं भवति आभियाधिकारे एतस्य सत्त्वात्। एवं अत्र अतः अत्र उच्यते यत् उपदेशे यदजन्तत्वम् इत्येव। अत्रापि यद्यपि एतत् कथनं वर्तते अन्येषां तु गुणो अजन्तत्वं न विहन्ति, अजन्तत्वं न विहन्ति, किन्तु यत् अजन्तत्वं तत्र उपदेशे वर्तते तस्य विहरणं भवति इति नागेशस्य कथनम्। अतः अयमेव तत्र व्यवहारः करणीयः। यः भाष्यकारः अत्र कथयति यत् चिण्वद्भावे उपदेशवचनं क्रियते ऋकारगुणस्य बलीयस्त्वात् कारिष्यते परत्वात् गुणे रपरत्वे च अनजन्त्वात् चिण्वद्भावः प्राप्नोति। अतः उपदेशकरणं कृतं वर्तते। तत्र अन्येषां यद् अजन्तत्वं वर्तते तथा भवितुमर्हति, तथापि समाधानम् अपेक्षते। किन्तु नागेशः कथयति यादृशम् अजन्तत्वम् उपदेशे वर्तते तादृशजन्तत्वं ऋग्भिन्नेषु इ उ रि इ उ लृ इ उ ए ओ इत्यादिषु तत्र तथा न स्यात्, किन्तु केवलं तत्र स्वरूप प्रदर्शनमात्रमेव वर्तते। सामान्यरूपेण अनजन्तत्वं केवलं तत्र रि लृ विषये एव भवितुमर्हति, अन्यत्र न भवितुमर्हति इति एतस्य तात्पर्यं भवति। अस्तु तावत्। अग्रे तावत् वार्तिकं वर्तते बधिभावा सीयुटि चिण्वद्भावो विप्रतिषेधेन। अपरं वार्तिकं वर्तते बधिभावात् सीयुटि चिण्वद्भावो भवति विप्रतिषेधेन। अर्थात यदा
हन धातोः बध इति आदेशः भवति तद्विषये एतत् चिन्तनं वर्तते। तो बधिभावात् सीयुटि परे चिणोद्भावः भवति। कथं भवति? विप्रतिषेधेन। तदा उच्यते बधिभावस्य कथं परत्वात् भवितुमर्हति विप्रतिषेधः कथमत्र भवितुमर्हेत्? अतः विप्रतिषेधः कथं भवति इति प्रदर्श्यते। बधिभावस्य अवकाशः कुत्र वर्तते? बध्यात्, बध्यास्तां, बध्यासु इति वर्तते। चिणोद्भावस्य अवकाशः कुत्र वर्तते? चिणोद्भावस्य अवकाशः वर्तते तावत् लृट् लकारे घानिष्यते अघानिष्यत्। अत्र घानिशिष्ट हन धातुः, अत्र कर्मणि लिट् लकारः, कर्मणि लिङ् लकारः, आशेष लिङ् लकारः अत्र वर्तते। ता प्रत्ययः तत् सीयुट् सिट् सुट् इति आगमौ जातौ। अत्र चिणवद्भावस्य इडागमः अत्र प्राप्नोति। चिणवद्भावस्य प्राप्तिः अत्र वर्तते। अथ च अत्र बधादेशस्य प्राप्तिर्वर्तते। किं स्यात्? बधादेशो वा चिणोद्भावो वा स्यात्। तत्र भाष्यकारः कथयति अत्र बधिभावा सीयुट् चिणोद्भावो विप्रतिषेधेन, अर्थात् परत्वात् अत्र चिणवद्भावः भवति, तेन घानिष्यते अघानिष्यत् इति रूपं सिद्ध्यते, घानिशिष्ट इति रूपं, घानिशीयास्ताम् इति रूपं सिद्ध्यते। चिणोद्भावः अत्र विप्रतिषेधेन भवति। अथ इदानीं चिणोद्भाव कृते पुनः अत्र कथं न भवितुमर्हति? जय श्री राम। न भवति। यतोहि अत्र एका परिभाषा वर्तते, पुनः प्रसंग विज्ञानात्। तो पुनः प्रसंग विज्ञानात् चिणोद्भावे कृतेपि हन धातुस्तु स एव, तर्हि तस्य स्थाने बधभावः स्यात्। तत् कथं न भवति? तदा उच्यते तस्य अनन्तरम् एका अपरापि परिभाषा वर्तते। का च सा परिभाषा? सा परिभाषा भवति सकृद्गतौ विप्रतिषेधे यद् बाधितं तद् बाधितमेव। अर्थात विप्रतिषेधे गतौ यत् सकृत बाधितं तद् बाधितमेव भवति, तस्य पुनः प्रवृत्ति न भवितुमर्हति। फलतः अत्र चिण्वद्भावेन परत्वात् बधादेशस्य बाधनात् पुनः तस्य बधादेशस्य चिण् कृते प्रवृत्तिर्न भवति इति तात्पर्यं वर्तते। एतद्विषये अत्र कैयटस्य किञ्चित् प्रतिपादनं वर्तते। पश्यामस्तावत् कीदृशं प्रतिपादनं। न च आर्धधातुके इति विषय सप्तम्य श्रणात् अंतरंगः बधिभावः, अर्थात आर्धातुके इति विषय सत्य, आर्धातुके विषय अत्र तो आर्धातुके इति विषय सप्तम्य श्रणात् अत्र बहिरंग भावः बधिभावः अत्र अंतरंगः भवति। तर्हि अंतरंगत्वात् बधिभावः चिणोद्भावं बाधेत इति कश्चन प्रश्नः। तदा तत्र उच्यते नैतदस्ति। लिंगि इति विशेष निर्देशात् परसप्तमी तद विशेषणात् आर्धातुके इत्यप्रसप्तमी, अर्थात तत्र लिंगि इति कथनात् अत्र लिंगि इति अत्र वर्तते, अत्र सप्तमी, सा च सप्तमी परसप्तमी वर्तते। अतः तस्य विशेषणत्वेन अत्र अनुवृत्तम् आर्धातुकेति पदम् इत्यत्रापि परसप्तमी वर्तते। यत्र तु विशेष निर्देशाभावः यथा अस्तेर्भूः इत्यादौ तत्रैव विषय सप्तमी विज्ञानम् भव्यादि सिद्ध्यर्थं वर्तते। एकाच उपदेश अनुदात्तात् इत्यत्र तु अत्र भाष्यकारः एतस्मिन् विषये विचारयति। यत्र बधिश्रेष्ठ इत्यत्र निपातन स्वरं प्रत्यय स्वरः बाधिष्यते अर्धातिकीयाः सामान्येन भवन्ति इत्येवं ब्रुवता लिंग इति विषय सप्तम्येव अभ्युपगता ततश्च अंतरंगत्वात् बधिभावः प्राप्नोति प्रतिपद विधेर बलीयस्त्वात् चिणद्भावो भवति इत्येवं रूपेण तत्र चिन्तितमस्ति। अत्र बाधिशिष्ट इति न क्षम्यतां, तत्र बाधिष्यते
इति प्रयोगः अत्र दत्तः वर्तते। बधिशिष्ट इति तु तत्रापि वर्तते। बधिशिष्ट इति कथं स्यात् तद्विषये अत्र चिन्तनमस्ति। अत्र विषये नागेशः तत्र खण्डनं विदधाति तस्य तत्र कथयति प्रतिपद्विधेः बलीयस्त्वात् चिणोद्भावो भवति इति विषये कथयति चिन्त्यमिदं निरवकाशत्वे सत्येव तस्य बलवत्वम् अत्र हन्ते इत्यंशः स्यादि विषये चरितार्थः स्यूडंशोऽपि अधिग्रहणादि विषयेऽपि चरितार्थः किंच बधादेशु प्रतिपद विहितः तस्मात् स्यसिष् तासिषु इत्यविषय सप्तमीति भाष्याशयः तद्विषये हनादीनां चिणवत्कार्यं कृतेषु तेषु तेषाम् ईडागमः इति सूत्रार्थः बधिभावादि इत्युक्ते अन्यादेश विषय धातूनां चिणोद्भाव विषये अनविधानात् अर्थात एतद् विषये चिणोद्भावस्य विधानमेव न भवति कृत्वा तन्न प्रवर्तते इति अनया रीत्या तस्य समाधानम् अत्र कृतवान् नागेशः। अस्तु तावत् अग्रे तावत् वार्तिकं वर्तते हानि णिगादेश प्रतिषेधश्च हानि णिगादेशानां प्रतिषेधो वक्तव्यः। हनिष्यते घानिष्यते इष्यते आइष्यते अध्येष्यते अध्यायिष्यते लुङीति हनि णिगादेशाः प्राप्नुवन्ति। लुङ् विषये हनि यत्र णिगादेशः प्राप्नोति स न भवेत् इति कृत्वा तस्य प्रतिषेधः वक्तव्यः इति कथनस्य आशयः अत्र। यतो लुङ् परे आर्धातुके विधीयमानः हनि णिगादेशः चिण निमित्त भवन्ति इति चिणोद्भावात् प्राप्नुवन्ति। इह यस्य चिण साक्षात् निमित्तं निर्दिष्टं तदपि अतिदिश्यते यथा युगागमः यस्या प्रकारान्तरेण चिण निमित्तं तदभवति यथा वृद्धि तेन हनि णिगादेशस्यापि प्रसंगः अत्र भवितुम् अर्हति इति कृत्वा अयम् आक्षेपः उत्थापितः तत्र वार्तिककारेण तद्व्याख्यात्रा भाष्यकारेण। भाष्यकारः एव तस्य समाधानमपि अत्र प्रस्तौति। अङ्गस्य इति प्रकरणात् आङ्गशास्त्रातिदेशात् सिद्धम्। किं तात्पर्यम्? यतोहि एतत् सर्वमपि कार्यं सर्वोऽपि विधिः अङ्गस्य इत्यधिकारे भवति। तेन अङ्गस्य यत् कार्यं तस्य प्रतिनिर्देशः अत्र भवति। न च हनि णिगादेशाः आङ्गाः भवन्ति। अर्थात् हनि णिगादेशः यः भवति सः तत्र अङ्गोद्देश्यकं कार्यं नास्ति इति कृत्वा तस्य प्रवृत्तिर्न जायते। अतएव एतस्य विषये कैयटः व्याख्याति अङ्गस्य इति प्रकृत्य यत् कार्यं विहितं तद् अतिदिश्यते तस्यैव प्राकरणिकत्वात् अर्थात् प्रकरणे सत्त्वात्। न च हनि णिगादेशः अङ्गस्य प्रकृत्य विहितः इत्येषाम् अत्र प्रसंगः एव नास्ति। तो एवं रूपेण अतीव शोभनं व्याख्यानम् एतस्य स्यसिष् सियुट् तासिषु भावकरणोर्विदेशे जनगतां चिणोदेश च इति सूत्रस्य विहितं तत्समपि व्याख्यानम् अत्र सम्पन्नं भवति। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।